ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते संस्कृतस्य कृते यजन् आत्मानमाप्तं मन्ये, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। नमो नमः। स्वागतम्। एतत् चित्रमस्ति गृहं, पुरातन गृहं, पुरातन गृहं। नूतनं गृहं, पुरातन गृहं, नूतनं गृहं। पुरातनं मंदिरं, पुरातनं मंदिरं, नूतनं मंदिरं, पुरातन मंदिरं, नूतन मंदिरं, पुरातन चिंतनम, नूतन चिंतनम, पुरातन दिनम, पुरातन वर्षम, नूतन वर्षम, नूतन दिनम, नूतनम, पुरातनम। दंतफेनकम, नूतनम दंतफेनकम, पुरातनम दंतफेनकम। पुस्तकम, कीदृशं पुस्तकम? पुरातनं पुस्तकम्। वदन्तु सर्वे। नूतन पुस्तकम्। नूतनं पुस्तकम्। ओ, नूतनं पुस्तकं वा पुरातनं? पश्यतु, पुरातनं पुस्तकम्। नूतनं पुस्तकम्। पश्यतु, नूतनं पुस्तकम्। पुरातनं पुस्तकं, पुरातनं पुस्तकम्। नूतनं पुस्तकम्। दन्तकूर्चः, दन्तकूर्चः, नूतनः दन्तकूर्चः अस्ति वा? भवतः पार्श्वे नूतनः दन्तकूर्चः अस्ति? पुरातन दन्तकूर्चः अस्ति। नूतनः दन्तकूर्चः। ओ, भवतः गृहं पुरातनम्। सत्यं सत्यं। नूतनं किम् अस्ति वदन्तु? मम पार्श्वे नूतनं दूरदर्शनम् अस्ति। भवतः पार्श्वे नूतनं किम् अस्ति? नूतनं कूलरम् अस्ति। मम पार्श्वे नूतन वस्त्रम् अस्ति। उत्तमम्। मम गृहं पुरातनः गृहम्। अरे, नूतनं किम् अस्ति वदतु? नूतनं नूतनं लैपटॉपम् अस्ति। ओहो, नूतनं उक्तवती, वदतु। मध्ये अन्यः उक्तवन्तः, वदतु। नूतनं किम् अस्ति? नूतनं नूतनम् अर्थात्
नूतनं चैट बॉक्स पश्यतु। वस्त्रं नूतनं हाँ नूतनं दूरभाषः अस्ति। हाँ पश्यतु दूरभाषः नूतनः अस्ति। दूरभाषः नूतनः अस्ति। वासरः नूतनः। नूतनः पुरातनः। बालकः नूतनः वृद्धः पुरातनः। बालकः नूतनः वृद्धः पुरातनः। नूतनः पुरातनः। पश्यतु नूतनः तालः अस्ति। नूतनः लॉक चषकः अस्ति। नूतनः नूतनः चमसः अस्ति। चमसः नूतनः चमसः। भवतः पार्श्वे नूतनः चमसः अस्ति वदतु। नूतनः चमसः कस्य पार्श्वे अस्ति? नूतन चमसः अस्ति। नूतनचमसः चमचः अस्ति। मम पार्श्वे नूतनः चमसः स्थालिका च अस्ति। उत्तमं नूतना स्थालिका अस्ति। पश्यतु नूतना स्थालिका। नूतनः चमसः नूतना स्थालिका और नूतनः विचारः अस्ति। नूतनः नूतना नूतनं। पुरातनः इति सर्वम् अस्ति। ओ रघुवीर जी लिखति पुरातनः स्वर्णम् अस्ति। ओल्ड इज गोल्ड। ओ स्वर्णः स्वर्णः पुरातनः अस्ति। सम्यक् सम्यक् वदन्तु पुरातनः किं किम् अस्ति भवतां पार्श्वे? पुरातनः अस्माकं गृहं पुरातनः अस्ति। गृहं पुरातनम् अस्ति। पुरातनं साइकलम् अस्ति। द्विचक्रिका पुरातना अस्ति। सुन्दरम्। पार्श्वे पुरातनः सङ्गणकम् अस्ति। पुरातनः सम्यक् पुरातनः सङ्गणकम् अस्ति। देशः भारतवर्षं पुरातनः अस्ति। अस्माकं भारतवर्षं यदि वयं वदामः भारतदेशः पुरातनः देशः। भारतवर्षं पुरातनं वर्षं। प्रलय महोदय किं वदति? भवता पार्श्वे पुरातनः ओमकार महोदयः पुरातनः शिक्षकः, प्रकाश महोदयः नूतनः शिक्षकः। ओम धन्यवादः। अहं नूतनः। नूतनः विचारः। नूतनः गायकः। कोऽपि जानाति वा नूतनः गायकः कः? नूतनः गायकः कः? वदन्तु वदतु वदन्तु। नूतनः गायकः नाम वदतु। नूतनः लज्जा मास्तु, लज्जा मास्तु वदतु। नेहा कक्कड़ महोदया। नेहा कक्कड़ अस्तु। नेहा कक्कड़ महोदया नूतन गायिका अस्ति। गायिका अस्ति। अरिजीत सिंह नूतना गायिका।
स्तः अस्ति। किशोर कुमार पुरान्तः गायकः अस्ति। किशोर कुमारः पुरातनः। पुरातनः गायकः। आनन्दिता भगिनी किं वदति? वदतु। अरिजित् सिंह नूतन अरिजित् सिंहः गायकः वदति। अस्ति। आम्, सम्यक्। नूतनः लेखकः अस्ति। कोऽपि अस्ति वा नूतनः लेखकः? वदतु कः अस्ति नूतन लेखकः? चेतन भगत नूतन भगत अस्ति। चेतन भगत नूतनः अस्ति। अहं शब्दं वदामि। नूतन लेखकः अस्ति। आम्, अहं शब्दं वदामि, सर्वे वदन्तु नूतनः, नूतना, नूतनम्। अहं शब्दं वदामि। गायकः, नूतनः गायकः। आम्, नूतनः गायकः, सम्यक्। लेखिका, नूतना लेखिका। लेखिका। पुरान्तः लेखिका। पुरातन मास्तु, नूतनं वदतु। दिनाङ्कः, नूतनः दिनाङ्कः। नूतनः दिनाङ्कः। वासरः, नूतनः वासरः। मङ्गलवासरः, नूतनः वासरः। अद्य शनिवासरः, श्वः रविवासरः, नूतनः रविवासरः। दिनं, दिनं, दिनं। नूतनः नूतनं दिनं। दिनं। जन्मदिनं, नूतनः जन्मदिनं। नूतनं जन्मदिनं। हे प्रिये सखे, नूतनं जन्मदिनं। गीतं, नूतनं जन्मदिनं। तिथि वदन्तु, तिथिः। तिथि स्त्रीलिङ्गे अस्ति। नूतना तिथिः। तिथिः दूरवाणी। तिथि नूतना। अच्छा, विचारः, नूतनः विचारः। नूतनः विचारः। दृष्टिः, दृष्टिः। नूतनः दृष्टिः। नूतना दृष्टिः। नूतनः दृष्टिः। वाणी, भाषा, भाषा, भाषा। नूतनः वाणी। नूतना भाषा। नूतना भाषा। नूतना भाषा। नूतना भाषा। तो स्पष्टं, पुल्लिंगे नूतनः, स्त्रीलिंगे नूतना, नपुंसकलिंगे नूतनम्। कोरोना वायरस नूतनः अस्ति। सत्यं, नूतनः वायरस, सत्यं। तो एक बार और से इसको रिपीट कर दीजिए। इदानीं पुरातनः, अहं शब्दं वदामि, सर्वे पुरातनः इति वदन्तु। वृक्षः, पुरातनः वृक्षः। फलं, पुरातनः फलं, पुरातनं स्थलं। पुरातनं फलं। प्रसादं, पुरातनं प्रसादं। चिन्तनं, पुरातनं चिन्तनं। पुरातनं चिन्तनं। ग्रन्थः, पुरातनः ग्रन्थः। पुस्तकं, पुरातनः पुस्तकं। पुरातनं पुरातनं। पश्यतु, INS विराट ज्ञानं। विराट जानन्ति वा? INS विराट,
Yes. Palm. पुरातनम IAS विमानम जलयानम INS विराट जलयानम पुरातनम जलयानम सम्यक् साधु इदानीम् अग्रे अहं पुनः पुरातनं जलयानम् पश्यन्तु पश्यन्तु चित्रं दृश्यते रफेल बहु जलम् अस्ति बहु जलम् अस्ति पुरातनं बहु जलम् अस्ति किंचित जलम् अस्ति किंचित जलम् अस्ति बहु जलम् अस्ति किंचित जलम् अस्ति ओ कुंभकर्णः बहु खादति कुंभकर्णः बहु खादति श्रीरामः किंचित खादति किंचित श्रीरामः बेर खादति बदरी फलम खादति किंचित खादति और कुंभकर्णः लड्डू बहु खादति उदरं पश्यतु बहु खादति मोदकं खादन्ति मोदकं खादति किंचित न बहु खादति बहु प्रद्योतं करेला किंचित खादति कारवेल्लम किंचित खादति किंचित खादति कारवेल्लम किंचित खादामि वदतु बहु अहं बहु वदामि बहु वदन्तु बहु वदति मम मित्रं पिज़्ज़ा खादति अहं किञ्चित् वदामि ओम उत्तमम् पिज्जां खादति बहु पिज्जां खादति प्रद्योतः आम् बहु न खादतु किंचित खादतु वदतु बहु करोमि अहं बहु कार्यं करोमि अहं बहु संगीत अभ्यासं करोमि आम् अहं वेणुवादनं करोमि अहं किंचित वेणुवादनं करोमि अहं किंचित वेणुवादनं करोमि किंचित करोमि बहु करोमि किंचित करोमि वदन्तु मम गृहे बहु प्रकाशः अस्ति बहु सूर्यस्य बहु प्रकाशः अस्ति भवतः गृहे प्रकाशः अस्ति वा नास्ति वदन्तु बहु प्रयोगं कुर्मः बहु पुस्तकम् अस्ति मम गृहे बहु पुस्तकम् अस्ति ओ उत्तमम् उत्तमम् अहम् अवकाशे बहु सुप्तामि आम् अहम् अवकाशे बहु शयनं करोमि वदन्तु बहु किं किं कुर्वन्ति भवन्तः बहु करोमि वदन्तु मम गृहे बहु जनाः अस्ति आम् उत्तमम् धन्यवाद बहु जलं वर्षति आषाढ़ मासे बहु वृष्टिः भवति अहं फेसबुक बहु दृश्यामि आम् आम् पश्यतु अत्र वेंकट महोदय पृष्टवान् पुरातनगृहं गुरुजी एक लाइट मोड पर लाता हूँ मम गृहे बहु मूषकः अस्ति
ये बढ़िया है। सम्यक्। मूषकाः सन्ति। मूषकाः सन्ति। पश्यतु, तो वयं वदामः बहु अस्ति किञ्चित् अस्ति। इदानीं किञ्चित् वाक्यं वदामः। भोजने भोजने मरीचिका किञ्चित् अस्ति। किञ्चित्। सम्यक्। हरिप्रसाद चौरसिया महोदयः बहु सम्यक् वेणुवादनं करोति। उत्तमम्। किञ्चित् अहं किञ्चित् दुःखं करोति। करोमि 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 करोमि। धन्यवादः गुरुजी। आम्। किञ्चित् अहं रसमलाई किञ्चित् खादामि। किञ्चित् रबड़ी बहु खादामि। वदन्तु। अहं रसमलाई किंचित खादति। खादामि। किंचित खादामि। किंचित किं किं कार्यं करोति? किंचित करोति। किंचित। अहं किंचित संस्कृतं वदामि। किंचित। अहं बहु पुस्तकं पठामि किंचित लिखामि। अहं बहु संस्कृत वदामि। अहं बहु संस्कृतं वदामि। गुरुजी, अहं किंचित चिंता करोमि। चिंतां करोमि। चिंतनं करोमि। चिंतां करोमि। सम्यक्। प्रलय महोदय अस्ति वा? प्रलय महोदय न वदति। किंचित् वदतु। प्रलय महोदय किंचित् वदतु। किंचित्। अहं किंचित् अंग्रेजी वदामि। तो बहु वदामि किंचित् वदामि। बहु कार्यं करोमि किंचित् कार्यं करोमि। किंचित्। हरि ओम। लक्ष्मण महोदय किंचित् ध्यानं ददातु। ध्यानम् अवधानं करोतु। प्रतिदिनं किंचित् ध्यानं करोतु। किंचित् ध्यानं करोमि। पश्यतु, एषः मार्गः दीर्घमार्गः। दीर्घ। दीर्घ। एषः मार्गः ह्रस्वमार्गः। ह्रस्व। दीर्घमार्गः ह्रस्वमार्गः। पश्यतु। ह्रस्व लिखामि। दीर्घ। दिल्लीतः नई दिल्लीतः कन्याकुमारी पर्यन्तं बहु दीर्घं मार्गः अस्ति। नई दिल्लीतः कन्याकुमारी पर्यन्तं बहु दीर्घमार्गः। नई दिल्लीतः कानपुर पर्यन्तं ह्रस्वमार्गः। लघुमार्गः। लघुमार्गः। दीर्घमार्गः लघुमार्गः। वदन्तु। सफलता मार्गं दीर्घम् अस्ति न लघुमार्गः अस्ति। आम्। परिश्रमाय दीर्घमार्गः। शॉर्टकट नास्ति। लघुमार्गः नास्ति। साफल्याय। वदन्तु। दीर्घ। हिंदी भाषां दीर्घ स्वरः अस्ति। आम्। दीर्घ।
बृहस्पति गृहं जानन्ति न बृहस्पति बृहस्पति गृहं दीर्घम् अस्ति पृथ्वी ह्रस्व अस्ति लघु अस्ति सूर्यः अतिदीर्घम् अस्ति अतिदीर्घः सूर्यः प्रकाशः अस्ति दीर्घः पश्यतु हिमालय पर्वतः दीर्घः अस्ति दीर्घः मम गृहे आम्रवृक्षः दीर्घः अस्ति दीर्घः वदन्तु ब्रह्मपुत्र नदी पत्रं दीर्घा अस्ति सत्यं सत्यं ब्रह्मपुत्र नदा बहु दीर्घा अस्ति मम नगरः गोरखपुर मध्ये विश्वस्य दीर्घ प्लेटफॉर्म अस्ति ओम तमाम सम्यक् माउंट एवरेस्ट दीर्घ अस्ति माउंट एवरेस्ट दीर्घ अस्ति माउंट एवरेस्ट दीर्घ अस्ति एयरटेल टावर दीर्घः अस्ति माउंट एवरेस्ट उन्नतः अस्ति माउंट एवरेस्ट उन्नतः अस्ति उन्नतः टॉल सरदार पटेल मूर्ति दीर्घमा अस्ति दीर्घ अस्ति उन्नतः अस्ति उन्नतः धन्यवाद गुरुजी दीर्घः विद्यालयस्य पाठ्यक्रमः दीर्घः अस्ति सत्यं मम विश्वविद्यालये मार्गः दीर्घम् अस्ति मार्गः दीर्घः धन्यवादः गुरुजी अत्र पुरातनाः वृक्षाः दीर्घाः सन्ति पुरातनाः वृक्षाः दीर्घाः सन्ति अक्षरधाम मंदिरम दीर्घाः सन्ति या उन्नताः सन्ति दीर्घाः सन्ति या उन्नताः सन्ति इदानीं दीर्घ किं किम् अस्ति वदन्तु एकमेकं वाक्यं सर्वे प्रलय महोदय नाम वदतु अस्माकं गृहं बहु दीर्घः अस्ति आम् गंगा नदी दीर्घा अस्ति आम् पाइथन फ्रेट ट्रेन दीर्घाम् अस्ति आम् दिल्ली नगरं दीर्घम् अस्ति आम् हिमालय पर्वत दीर्घतः उन्नतः अस्ति आम् नर्मदा तटे गीता मार्गः दीर्घः अस्ति आम् सर दीर्घ का मतलब लंबा होगा ना बड़ा तो नहीं मतलब दोनों के लिए अलग शब्द है या सेम बड़ा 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 ही होगा दीर्घ मार्गः कहते ना सफलता का कोई शॉर्टकट नहीं होता शॉर्टकट अर्थात लघु मार्गः और सफलता हेतु कौन सा मार्ग है दीर्घ मार्गः और उन्नतः बने उन्नतः और वामनः पश्यतु उन्नतः और वामनः निम्ब वृक्षः वामनः नारिकेल वृक्षः उन्नतः उन्नतः माउंट एवरेस्ट उन्नतः गुरुजी यूकेलिप्टस वृक्षः दीर्घः अस्ति सम्यक् राजमहलं दीर्घः वेंकट नारायण महोदय अमेरिकातः दीर्घ समयं प्रयाणं कृत्वा गृहम् आगतवान्
उत्तमं बहु सम्यक् बहु सम्यक् एतत् कदा सम्यक् लिखति हाँ महोदय सम्यक् लिखति एकं महोदय प्रश्नं कृतवान् वेङ्कटनारायण महोदय प्रश्नं कृतवान् पुरातन गृहं या पुरातनं गृहं द्वयमपि शुद्धं पुरातन गृहं एक शब्दः पुरातनं गृहं संयुक्त शब्दः तो यथा दीर्घः दीर्घा दीर्घम दीर्घः दीर्घा दीर्घम हाँ दीर्घा नदी दीर्घा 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 दर्शक दीर्घा बहु दीर्घा क्रिकेट मैच चलति ना अद्य जानन्ति अद्य जानन्ति जानन्ति हाँ क्रिकेट क्रीडा अस्ति हाँ तो दीर्घा किं हाँ दीर्घा देशः चाइना देशः दीर्घः हाँ सम्यक् रशिया देशः अति दीर्घः भारतवर्षं बहु दीर्घः अस्ति हाँ दीर्घः दीर्घं किं किम् अस्ति वदन्तु दीर्घम् अस्ति दीर्घं पाकिस्तान देश दीर्घ दीर्घ अस्ति नास्ति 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 दीर्घ नास्ति लघु अस्ति लघु तदेव वदति नमस्कार संस्कृत भाषायां ज्ञान भण्डारः दीर्घः अस्ति दीर्घः अस्ति ज्ञानमार्गः दीर्घः अस्ति ज्ञानमार्गः दीर्घः उत्तमं ईश्वर वामनः अवतारः सत्यं भारतस्य इतिहासः भारतस्य इतिहासः दीर्घः अस्ति सत्यं पुरातनः अस्ति दीर्घः अस्ति बहु यूएसए देश दीर्घ देश सम्यक् तो दीर्घः और लघु संस्कृत भारती संगठन दीर्घ अस्ति संघटनं दीर्घम् अस्ति संस्कृत भारती दीर्घा अस्ति दीर्घा अस्ति धन्यवाद गुरुजी पश्यतु पश्यतु जाम्बूफलं दीर्घं फलम् किं फलं जाम्बूफलं जम्बूफलं लघुफलं जम्बूफलं लघुफलं लघु पनसंफलं दीर्घमस्ति पनसंफलं फलं दीर्घमिति युज्यते वा फलस्य कृते बृहत् अथवा लघु करणीयम् जम्बूफलवृक्षः दीर्घः सम्यक् जम्बूफलस्य वृक्षः दीर्घः सिलेबस् बहु दीर्घः अस्ति सम्यक् पाठ्यक्रमः सिलेबस् अर्थात् पाठ्यक्रमः जम्मू गुरुजी विद्युत खंभ दीर्घ अस्ति दीर्घ नास्ति उन्नतः अस्ति उन्नतः अस्ति धन्यवाद गुरुजी विद्युत स्तंभः स्तंभः जम्मूतः कन्याकुमारी सम्यक् दूरम् अस्ति दूरी जम्मूतः कन्याकुमारी मार्गः दीर्घः अस्ति सम्यक् उत्तमं पश्यन्तु अग्रे चाइना वॉल दीर्घम चाइना वॉल दीर्घ ग्रेट वॉल ऑफ चाइना दीर्घ भित्ति अस्ति बहु दीर्घ भित्ति अस्ति गुरुजी विजय स्तंभ दीर्घ अस्ति लिमोजिन कार दीर्घ अस्ति सम्यक् दीर्घ अस्ति लिमोशन कारः कारयानं कारयानं दीर्घम् अस्ति दीर्घम्
राजप्रासादम्। A1 विमानं दीर्घम् अस्ति। अमेरिकन राष्ट्रपतेः A1 विमानं दीर्घम् अस्ति। पश्यतु, चित्रं पश्यतु। उन्नतः पुरुषः। लंबूजी लंबूजी, हाँ बोलो टिंगूजी। हाँ, तो उन्नतः पुरुषः वामनः पुरुषः। वामनः वर्ल्ड रिकॉर्ड धारिणो। पश्यतु, बहु वामनः अस्ति। पाकिस्तान वामनः देश। अस्तु अरे अस्तु, भवान् पाकिस्तान विषये बहु वदति। वामनः देशः इति वदति। अग्रे भारते मेलनं कारिष्यति एषः। व्हाइट हाउस गृहं दीर्घमस्ति। सम्यक्। गृहं दीर्घमस्ति। पश्यतु, बालिका दीर्घा, उन्नत महिला। अत्र उन्नता महिला, महिला नास्ति, अत्र बालिका अस्ति। बालिका उन्नता, बालकः वामनः। विपरीतम् अस्ति। प्रलय महोदय। हाँ महोदय, विपरीतम् अस्ति। हाँ स्यात्। भवान् तादृशं न प्राप्नोतु। एफल टावर उन्नतः अस्ति। सम्यक्, उत्तमम्। गुरुजी, खली उन्नत पुरुष अस्ति। कः? खली खली खली। दारा सिंह उन्नत पुरुष अस्ति। दारा सिंह उन्नतः, दारा सिंह बलिष्ठः। बलिष्ठः दीर्घः इति। उन्नतः इदानीं दीर्घः यथा स्थाने उन्नतः वदामः। उन्नतः, हिमालय पर्वतः उन्नतः। उन्नतः। अमिताभ बच्चन उन्नत पुरुष अस्ति। आम्, कुतुब मीनार उन्नतः। वदन्तु, उन्नतः किमस्ति? उन्नतः भारत देश उन्नतः अस्ति। चिन्तनम् उन्नतम् अस्ति। चिन्तनम् उन्नतम् अस्ति। विचारः उन्नतः अस्ति। विचारः उन्नतः। दृष्टिः उन्नता, उन्नता दृष्टिः। उन्नतः। वदन्तु। उन्नतः विचारः सफलता मार्ग अस्ति। स्वामी विवेकानन्दः वदति, उन्नतं चिन्तयतु। उन्नतं, चिन्तने का दरिद्रता इति वदति स्वामी विवेकानन्दस्य कथा। चिन्तने का दरिद्रता, उन्नतं चिन्तयतु। वदन्तु, उन्नत वाक्यानि वदन्तु। मापिका उन्नता अस्ति। गुरुजी, आम्, जया बच्चन वामन महिला अस्ति। आम् आम्, वामना अस्ति। सत्यम्। अस्माकं प्रधानमन्त्री उत्तकम् अस्ति। एतत् सम्यक् लिखितवती। दीपा कर्माकर वामना अस्ति, किन्तु तस्याः ओलम्पिक् साफल्यं दीर्घा अस्ति। उत्तम, दीर्घं साफल्यम्। सत्यम्। अन्ये वदन्ति वा? वामनः वदन्तु। वामन प्रयोगः। वामनः। सम्यक्। नक्षत्रे वामनम् अवतारम्। अट्टालिकाः उन्नताः सन्ति। पश्यतु। अवतारम्।
किं लक्ष्मण महोदय पुनः वदतु। बल्कि अवतार वामनम। ओ वामनः। कोरोना वायरस बहु वामनः अस्ति। ओ अहं न जाना। ए वामनम् अवतारम्। अस्तु लघु अस्ति महोदय, अंशुमान् महोदय लघु अस्ति। कोरोना वायरस बहु सूक्ष्म अस्ति। सूक्ष्म, अति सूक्ष्म, अति सूक्ष्म अस्ति। सम्यक्। इदानीम् अग्रे पश्यामः। वामनः, उन्नतः, एतत् सर्वं विशेषण प्रयोगः अस्ति। यथा उन्नतः, उन्नता, उन्नतं, दीर्घः, दीर्घा, दीर्घम्। अग्रे पश्यन्तु, अहं पुनः दर्शयामि अग्रिमम्। मम पार्श्वे एक वामन उत्पीठिका अस्ति। वामना उत्पीठिका अस्ति। सम्यक्, साधु। मम पार्श्वे उन्नतः दण्डः अस्ति। वामनः यष्टि अस्ति। वामना यष्टिः। यष्टि अर्थात् छड़। वामनात् यष्टि अस्ति। यष्टि अर्थात् छड़, दण्ड, दण्डः। आम् आम्। पश्यतु, गजाननः, गजाननः गणेशः स्थूलः अस्ति। कथमस्ति? स्थूलः अस्ति अर्थात् विनायकः स्थूलः अस्ति। फैट फैट। विनायकः स्थूलः अस्ति। टुनटुन अस्ति। किमस्ति? टुनटुन। टुनटुन जानन्ति? नास्ति नास्ति। टुनटुन किमस्ति? टुनटुन अर्थात् यः सम्यक् एवं चलति, टुनटुन अस्ति। पश्यतु, विनायकः, मीनाक्षी देवी अस्ति वा अत्र? एषा मीनाक्षी देवी अस्ति? कोऽपि परिचिनोति? मीनाक्षी अस्ति वा काञ्ची? अहं न स्मरामि। कार्तिकेयः अस्ति। अस्तु, कार्तिकेयः कृशः अस्ति। गणेशः स्थूलः अस्ति। कृशः स्थूलः। लिख देना। मूषकः कृश अस्ति। कृशः। कृशः का मतलब पतला होगा। लघु अस्ति। मूषकः लघु अस्ति। गजः, गजः स्थूलः। गज, गज, क्षमा क्षमा, गज स्थूलः अस्ति। लालू प्रसाद यादवः टुनटुन अस्ति। स्थूल अस्ति। फेटी फेटी। स्थूलः अस्ति। लालू प्रसाद यादव स्थूलः अस्ति। टुनटुन अस्ति। अमजद खान स्थूलः अस्ति। गच्छति। किं किं? सर एक क्वेश्चन। अमजद खान स्थूलः अस्ति। सर ये कृशा का मतलब पतला होता है या सामान्य होता है? मतलब मोटा, पतला। ऐसे ऐसे जो होता है। थैंक यू सर। और सर सामान्य के लिए क्या यूज करेंगे कि सामान्य है? नॉर्मल, सामान्य, सामान्य। गुरुजी, तारक मेहता में जो डॉक्टर हाथी आते हैं वो स्थूल हाथी। गुरुजी कृशः लिखन्तु। लिखा में महोदय, लिखा में लक्ष्मण महोदय, लिखा में। सास बहू के सीरियल में कोई न कोई स्थूला भवति और कोई न कोई कृशा भवति। स्थूलः और कृशः। वदतु, अन्यः कोऽपि स्थूलः अस्ति वा? भवन्तः जानन्ति स्थूलः? मनुष्यः अति खादित्वा स्थूलः भवति, परन्तु व्यायामं कृत्वा पुनः स्वास्थ्य लाभं। कोरोना काले कः व्यायामं कृतवान्? वदतु, कः कृशः अभवत्? भवतः नहीं राधिका, भवान्।
हाँ, कोरोना काले कोऽपि स्थूलः अस्ति अभवत् वा वदतु। कोरोना काले कोरोना काले अहं स्थूलः अभवम्। ओ भवान् स्थूलः जातः। ओ हाँ 4 kgs 4 kg परिमितम्। कृष्य कृतवान्। करुणा काले जना स्थूला भवति। भवन्ति। करोना काले महिला कृष्यः कृतवान्। किं कृतवान्? कृष्ण कृता। हाँ सत्यं, गृहे सर्वं कार्यं करणीयं वा? कथं? तत्र पतिः अस्ति, साहाय्यं करोति, कृशः भवति इति न वक्तव्यम्। अस्तु अस्तु, पति सर्वं कार्यं करोति। पति महोदय कार्यं न करोति महोदय। यः अस्ति सः एव पृष्टव्यः। वेङ्कट महोदय कार्यं करोति वा गृहे? अस्तु अस्तु, यस्य नास्ति सः न जानाति। न वेङ्कट महोदय न कुर्यात्, तस्य सम्यक् अस्ति। अग्रे गच्छामः। प्रद्योता किं ददाति मध्ये मध्ये चैट् बाक्स् मध्ये? हाँ, एकवारं कृपया वाक्यानि वदामः। कृशः इति प्रयोगः करोतु। एकमेकं वाक्यं वदतु। कृशः। मार्काण्डे कृशः अस्ति। मार्कण्डेयः कृशः। क्षम्यतां भवान्। अस्तु। It is स्थूलः used for all 3 genders. स्थूलः no. स्थूलः हाँ वदामि। तत्र अस्ति स्थूलः, स्थूला, स्थूलम्। केवलं स्थूलः न, स्थूलः, स्थूला, महिला स्थूला, पुरुषः स्थूलः। स्थूलः, स्थूला, स्थूलम्। कृशः, कृशा, कृशम्। महिला कृशा, बालिका कृशा, तन्वी कृशा, युवती कृशा। कृशा। कोरोना काले अहम् आवश्यकः कार्ये कार्यालयम् आगतवान्। अस्तु, अत्र कृशः प्रयोगः कुत्र? नास्ति, किन्तु वाक्यं तु अस्ति। भवतु। मम माता कृशा अस्ति। मम माता कृशा अस्ति। उत्तमम्। पश्यतु चित्रं, पश्यतु। मोटू पतलू। मोटू पतलू जानन्ति सर्वे? मोटू पतलू। मोटू जी मोटू समोसा खादन्ति। मोटू स्थूलः, पतलू कृशः। कृशः। मोटू बामनः, पतलू उन्नतः। सत्यं सत्यं। पश्यतु, इंस्पेक्टर अपि अस्ति। ग्रन्थालयः किमर्थम्? पठनार्थं। पठनार्थं पठितुं। ग्रन्थालयः पठितुं, पठनं कर्तुं, पठितुं। क्रीडाङ्गणं किमर्थम्? क्रीडां कर्तुं, क्रीडितुं, क्रीडां कर्तुं, खेलितुं, खेलितुं, क्रीडितुं। लेखनी किमर्थम्? लेखितुं। लेखितुं। दूरवाणी किमर्थम्? सम्भाषणं। सम्भाषणं कर्तुं, चैट् द्रष्टुं, वाट्सएप चालितुं। किमर्थं दूरवाणी किमर्थं? भाषणार्थं।
हाँ यो तुम बाबा अब तुम बनाना बोलो पिलाना पिलाना अहम क्रियां वदामि कृपया मध्यवार्तां न कुर्वन्तु अहम क्रियां वदामि पठनं कर्तुं पठितुं क्रीडां कर्तुं क्रीडितुं लेखनं कर्तुं लेखितुं संभाषणं कर्तुं संभाषयितुं संभाषणं कर्तुं संभाषयितुं गच्छति प्रलय महोदय पठति वा गच्छतुं गन्तुं गच्छति गन्तुं ये पूर्व पठित विषय है, हमने पढ़ लिया इसको ऑलरेडी। गच्छति गन्तुं पतति पतितुं क्रीडति क्रीडितुं हसति अरे भवन्तः वदन्तु हसति सर्वे वदन्तु सर्वे सर्वे वदन्तु प्रलय महोदय भवान् क्रियां वदतु सर्वे हसितुं कपिल शर्मा शो पश्यन्ति खादति खादति किं भविष्यति खादितुम् अहं खादितुम् उपाहारगृहं गच्छामि उपाहारगृहं वदति वक्तुं वदति वदितुं वक्तुं अरे तर्हि भवन्तः वदन्तु अहं गलत सलत वदामि वक्तुं पिबति पिबति पिबितुं पातुं पिबति अस्ति पातुं नयति नयति नेतुं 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 ददाति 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 द्रष्टुं ददाति दातुं पश्यति द्रष्टुं पश्यति पृच्छति पृच्छति त्यजति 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 पृच्छति त्यजति त्यक्तुं त्यक्तुं आम् जानाति ज्ञातुं करोति कर्तुं स्मरति स्मर्तुं स्मरति स्मर्तुं शृणोति शृणोति श्रोतुं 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 पिबति पिबति प्रद्योतः मा करोतु रे पातुं उत्तिष्ठति उत्थातुं उपविशति उपविष्टतुं उपविशति उपविष्टतुं उपवेष्टुं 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 उत्तिष्ठति उत्थातुं उत्थातुं सत्यं स्थापयति स्थापयितुं किमर्थम् अत्र लिखति कः करोति एतत् गुरुजी किमर्थं लिखति गुरुजी गुरुजी मा लिखतु अहं न लिखामि भवान् न लिखति किन्तु कोऽपि गुरुजी लिखति तो अच्छा और एक बार संभाषणम बता दीजिए संभाषयितुं संभाषयितुं आम् आगच्छति आगन्तुं गच्छति गन्तुम् अहं वाक्यं वदामि प्रलय महोदयः भवान् भोजनालयं गच्छति किमर्थम् भोक्तुम् अथवा खादितुं भोजनालयं गच्छामि एवं भवान् विद्यालयं गच्छति किमर्थम्
क्रीडितुम। पठितुम। हाँ, पठितुम। अहम तु क्रीडितुम गच्छामि, राधिका अपि गच्छति। हाँ, अस्तु। इदानीं मां कौन पृच्छामि, लिख रहा है? आनन्दी, वाणी भगिनी किमर्थं सम्भाषणवर्गम् आगच्छति? वदतु। वाणी भगिनी वदति। वाणी भगिनी वदतु, किमर्थं सम्भाषणवर्गम् आगच्छति? सम्भाषयितुं संस्कृतकक्षाम् आगच्छामि। सम्यक्, सम्भाषयितुम्, उत्तमम्। रघुवीर महोदयः किमर्थं कार्यालयं गच्छति? कार्यं करोतु। अहं न जानामि महोदय। कार्यं कर्तुं। कार्यं कर्तुं। धन्यवादः। अस्तु। सिन्धुश्री भगिनी किमर्थं भोजनालयं गच्छति? पाचनं कर्तुं। पक्तुं। पाचितुं। गुरुजी मां लिखते। वारं वारं लिखन्ति। पक्तुं गच्छति, उत्तमम्। अस्तु। प्रकाश महोदय, अहम् एकं प्रश्नं करोमि। पृच्छतु। अहं करोमि, भवतः कृते प्रश्नः अस्ति। भवान् गंगा नदीं किमर्थं गच्छति? अहं स्नातुं गंगातीरं गच्छामि, गंगा नदीं गच्छामि, स्नातुं। तो गंगा तीरे गच्छामि। मैं गंगा प्रवाहे भवान् किं गच्छति? अहं स्नातुं गच्छामि, तरितुं न जानामि, तरितुं न गच्छामि, भयं भवति। पश्यतु भवतां कृते स्मरति स्मर्तुं, तरति तर्तुं नास्ति, तरति भविष्यति तरितुं। पश्यतु सिमिलर् अस्ति, करोति कर्तुं, स्मरति स्मर्तुं, तरति तर्तुं, किन्तु न भवति, तरति तरितुं। सम्यक् अस्ति। सत्यम्। अस्तु, अग्रे गच्छतु। इदानीं कः करोति रे? वाक्यानि वदेयुः। इतोपि कतिचन जनाः महोदय बहु पीडयति, वाक्यानि स्क्रीन् वदन्तु। शेर् बन्द पिधानं करोतु। पश्यतु, पूर्ण डिजाइनिंग मध्ये Who is writing कृतवान्। demo participants in oceans? Tarati means swimming. सिंधुश्री भगिनी, स्विमिंग, तैरना। वृद्धः पुनः लिखति एषः, किमर्थं वारं वारं करोति? कः लिखति? आइडेंटिफाई करोतु, अहं कथं न जानामि। कः लिखति? महोदय, टॉप संगणकयन्त्रे उपरि अस्ति, यत् कः लिखति? अरे ये तो कथं जानामि भैया। किमहं भाषायां वदामि? वदतु। ये ऊपर में जाएंगे महोदय, तो एक व्यू ऑप्शंस होगा, व्यू ऑप्शंस करके। शो नेम ऑफ एनोटेटर कह दीजिए। विकल्पः ऊपर शो नेम एनोटेटर। उधर होस्ट के पास ही ऑप्शन होता है। होस्ट तो अहमेव अस्मि, होस्ट। तो भवान् उपरि व्यू ऑप्शंस अस्ति न वा? व्यू ऑप्शन स्लाइड उपरि, स्लाइड उपरि वा? स्लाइड के उपरि। अच्छा, होस्ट एव द्रष्टुं शक्नोति। यू आर शेयरिंग जूम मध्ये बगल में टॉप पे व्यू। भवतु अधुना यः करोति स्म सः, महोदय अधुना यः करोति सः न करोति, अग्रे गच्छतु। पुनः करोति, एषः गुरुजी न त्यजति एव। किमर्थं? एतत् किं लिखति? कौन हो भाई? युवकः कार्यालयं गन्तुं। अहं जानामि।
युवकः कः कार्यालयं लिखति भवान् जानाति चेत् वदतु। नाम वदतु, नाम कः करोति तस्य नाम वदतु। महोदय इसीलिए मैं कह रहा हूँ ऊपर में जाके शो नेम ऑफ एनोटेटर कर दीजिए, तो जो भी कर रहा है उसका नाम आ जाएगा। जी जी। और नहीं तो हम लोग एनोटेशन डिसेबल भी कर सकते हैं। हाँ डिसेबल कीजिए, नहीं तो शो नेम कर दीजिए, जो भी करेगा उसका नाम ही आ जाएगा। हाँ आपने डिसेबल कर दिया। हो गया ऊपर आ न नाम आगे न आगच्छति वा कः करोति। शो एनोटेटर्स नेम। युवकः कार्यालयं गन्तुं यानस्य आरक्षणं करोति। कार्यालयं गन्तुम् आरक्षणं करोति। किमर्थम् आरक्षणं करोति? तस्य उद्देश्यः कः? कार्यालयं गन्तुं गमनम् उद्देश्यः। किमर्थम् आरक्षणं करोति? ये गुरुजी बहिः गन्तुम् इच्छामि। पश्यतु, बहिः गन्तुम् इच्छामि। Go to more there remove rights for parties. अस्तु न मिलति अनन्तरं पश्यामि। बहिः गन्तुम् इच्छामि किन्तु कोरोना अस्ति, भयम् अस्ति। बहिः गन्तुम् इच्छामि, अहं कार्यं कर्तुम् इच्छामि किन्तु बहु निद्रा आगच्छति। अहं संस्कृतेन सम्भाषणं कर्तुम् इच्छामि किन्तु अहं न वदामि। रावणः शक्तिशाली दुर्जनः न बहूनां जनानाम् एतदेव वक्तव्यं भवति महोदय अहं संस्कृतम् अवगच्छामि, समझ में आगच्छति किन्तु न वक्तुं शक्नोमि इति वदन्ति। महोदय मैं संस्कृत में बोलना चाहता हूँ। हरिओम प्रलय महोदय, बहवः जना वदन्ति महोदय मैं संस्कृत में बोलना चाहता हूँ, संस्कृत समझ में आ जाती है लेकिन मैं संस्कृत में बोल नहीं पाता। कारण क्या है महोदय? तो कारण यही है कि संस्कृत में बोलने का प्रयत्न ही नहीं करता, और कोई कारण नहीं है। एक ही कारण है, संस्कृत को सुनकर बोलने का प्रयत्न करेंगे तो कल हम भी बोलेंगे और आप भी बोलेंगे, किंतु संस्कृत को सुनकर एक मिनट, केवल संस्कृत को सुनकर केवल लिखने का काम करेंगे तो बोलना नहीं आएगा। बोलने के लिए बोलना पड़ेगा। गलत होगा, डरना नहीं है, बिना डर के बोलना पड़ेगा। हाँ वदतु पृच्छतु। भारतवर्ष दीर्घ राष्ट्र अस्ति किंतु शांत प्रिय राष्ट्र अस्ति। हाँ शांत प्रिय। हाँ सम्यक। रावणः शक्तिशाली किंतु दुर्जनः, किंतु दुर्जनः। यदि किंचित् जनाः पठितुं न इच्छन्ति तर्हि ते सत्यम् उत्तमं। राधिका भगिनी सम्यक् लिखितवती, धन्यवादः। तर्हि पठितुं न इच्छन्ति तर्हि स्क्रीन् मध्ये रेखाङ्कनं कुर्वन्तु। किन्तु शक्तिशाली किन्तु रामः शक्तिशाली किन्तु करुणामूर्ति। पश्यतु, पुत्रः बुद्धिमान् अस्ति किन्तु न पठति। किन्तु प्रलय महोदयः हावड़ा मध्ये अस्ति। इसका क्या मतलब हुआ? कस्य? नवीन जी महोदय से नाम ना आगे गुरुजी मुझसे लिखा जा रहा था मेरा मन, इसका क्या मतलब है? नवीन मेहता महोदय से लेखनमस्ति चैट बॉक्स मध्ये। गुरुजी मेरा तो एक फोटोग्राफ वाला अकाउंट है, ये दो अकाउंट दिख रहे हैं मेरे।
तो आपके आपके दो अकाउंट अकाउंट दिख से रहे हैं। किसी और ने भी लॉगिन किया है और वो कह रहा है कि मैं लिखूंगा मेरा मन। ये कौन लिख रहा है? मैं नहीं लिख रहा गुरुजी। ओ, इसका तात्पर्य आपका कोई एक और अकाउंट है, इस पे लॉगिन करके है, तो हम नहीं, मुझे नहीं मालूम, मैं देखता हूँ कौन कर रहा है शैतानी। एक मिनट, हम अभी उनको, लेकिन 2 है, कैसे पता चलेगा? नहीं नहीं, मैं अभी एक बार अपने आप को बाहर करके देखता हूँ गुरुजी, गलत लिख रहा है कोई। गुरुजी मुझसे लिखा जा रहा था मेरा मन, ये क्या बात हुई? अस्तु। देखता हूँ गुरुजी, किसी ने शैतानी, मेरा तो एक ही अकाउंट है जिसमें फोटोग्राफ है मेरा। हाँ वही तो, कैसे हुआ? चलो, कोई मेरे नाम से किसी ने अकाउंट बना लिया आपके यहाँ। वो आपकी ईमेल आईडी यूज किया है ना, तो हम थोड़ी ना बता। हाँ, ये किसने कर रहा है कौन, देखना पड़ेगा गुरुजी। देखता हूँ गुरुजी, मैं बंद करता हूँ एक बार। हाँ नहीं, अभी कक्षा के बाद करिएगा, चले। हाँ तो ठीक है, ठीक है, ठीक है। किंतु प्रयोगम करो, तो किंतु अहम वक्तुम इच्छामि किंतु प्रयत्नं करोमि। अहम इतोपि पठितुम् इच्छामि किंतु समयः समाप्तः। आम सत्यम प्रलय महोदय, अहमपि पाठितुम् इच्छामि किंतु समयः समाप्तः, किं करोमि? हाँ अस्तु, तो अत्र समयः समाप्तः अस्ति, पाठितुम् इच्छामि किंतु समयः समाप्तः, तो किंतु प्रयोगं कुर्मः। किंतु परंतु जानन्ति सर्वे, किंतु यद्यपि बहु अधिकं न पठतु किंतु व्यवहारं पठतु। किंतु अस्तु, तर्हि वयम् अद्य किंतु विषये अग्रिम कक्षायां चर्चयामः। एक प्रद्योत महोदयः वदति, प्रद्योत भैया वदति किम् एकं जन्मदिनस्य गीतं, तो जन्मदिनस्य गीतम् अत्र न दर्शयामि। नेक्स्ट क्लास अहम् उक्तवान्। अग्रिम कक्षायां नेक्स्ट क्लास एकं गीतम् अस्ति, भवान् यूट्यूब मध्ये पश्यतु। जन्मदिनं हे ए प्रिये सखे, ऐ प्रिय सखे, अन्वेषणं करोतु।